शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये। अथ श्रीगणपतिसहस्रनामस्तोत्रम्। अस्य श्रीगणपतिसहस्रनाममहामन्त्रस्य गणकऋषिः, निचृद्गायत्री छन्दः, गां बीजम्, गीं शक्तिः, गूं कीलकम्, गं गणपतिर्देवता, महाविघ्न प्रमुच्यते, महादोषात् प्रमुच्यते, मम महाफलप्राप्त्यर्थे सर्वकार्यसिद्ध्यर्थे पूर्णफलसिद्ध्यर्थे जपपारा।